अथ 70तमः सर्गः। भरते ब्रुवति स्वप्नम् दूतास्ते क्लान्तवाहनाः प्रविश्यासह्य परिखम् रम्यम् राजगृहम् पुरम् समागम्य च राज्ञाते राजपुत्रेण चार्चिताः राज्ञः पादौ गृहीत्वा च चमूचुर्भरतम् वचः पुरोहितस्त्वान् कुशलम् प्राह सर्वे च मन्त्रिणः वरमाणश्च निर्याहि कृत्यमात्यैकम् त्वया इमानि च महार्हाणि वस्त्राण्याभरणानि च प्रतिगृह्य विशालाक्षमातुलस्य च दापय अत्र 20 कोट्यस्तु नृपतेर्मातुलस्य ते 10 कोट्यस्तु सम्पूर्णास्तथैव च नृपात्मज प्रतिगृह्यतु तत्सर्वम् स्वनुरक्तः सुहृज्जने दूतानुवाच भरतः कामैः सम्प्रतिपूज्यतान् कच्चित् सकुशली राजा पिता दशरथो मम कच्चिदारोग्यता रामे लक्ष्मणे च महात्मनि आर्या च धर्मनिरता धर्मज्ञा धर्मवादिनी अरोगा चापि कौसल्या माता रामस्य धीमतः कच्चित् सुमित्रा धर्मज्ञा जननी लक्ष्मणस्य या शत्रुघ्नस्य च वीरस्य अरोगा चापि मध्यमा आत्मकामा सदा चण्डी क्रोधना प्राज्ञमानिनी अरोगा चापि मे माता कैकेयी किमुवाचः एवमुक्तास्तु ते दूता भरतेन महात्मना ऊचुः सम्प्रश्रितम् वाक्यमिदम् तम् भरतम् तदा कुशलास्तेन रव्याघ्र येषाम् कुशलमिच्छसि श्रीश्च त्वाम् वृणुते पद्मा युज्यताम् चापि ते रथः भरतश्चापि तान् दूतानेव मुक्तोऽभ्यभाषत आपृच्छेऽहम् महाराजम् दूताः सन्त्वरयन्ति माम् एवमुक्त्वा तु तान् दूतान् भरतः पार्थिवात्मजः दूतैः सञ्चोदितो वाक्यम् मातामहमुवाचः राजन् पितुर्गमिष्यामि सकाशम् दूतचोदितः पुनरप्यहमेष्यामि यदा मे त्वम् स्मरिष्यसि भरतेनैव मुक्तस्तु नृपो मातामहस्तदा तमुवाच शुभम् वाक्यम् शिरस्याघ्राय राघवम् गच्छतातानुजाने त्वाम् कैकेयी सुप्रजास्त्वया मातरम् कुशलम् ब्रूयाः पितरम् च परम् तप पुरोहितम् च कुशलम् ये चान्ये द्विजसत्तमाः तौ च तातमहेश्वासौ भ्रातरौ रामलक्ष्मणौ तस्मै हस्त्युत्तमांश्चित्रान् कम्बलानजिनानि च सत्कृत्य केकयो राजा भरताय ददौ धनम् अन्तःपुरेति संवृद्धान् व्याघ्रवीर्यबलोपमान् दंष्ट्रायुक्तान् महाकायान् क्षुनश्चोपायनम् ददौ रुक्मनिष्कसहस्रे 216 च सत्कृत्य केकयी पुत्रम् केकयो धनमादिशत् तदा मात्यानभिप्रेतान् विश्वास्यांश्च गुणान्वितान् ददावश्वपतिः शीघ्रम् भरतायानुयायिनः ऐरावतानैन्द्रशिरान्नागान् वै प्रियदर्शनान् खरान् शीघ्रान् सुसंयुक्तान् मातुलोऽस्मै धनम् ददौ सदत्तम् केकयेन्द्रेण धनम् तन्नाभ्यनम् दता भरतः केकयी पुत्रो गमनत्वरया तदा बभूव ह्यस्य हृदये चिन्ता सुमहती तदा त्वरया चापि दूतानाम् स्वप्नस्यापि च दर्शनात् सस्ववेश्माभ्यतिक्रम्य नरनागाश्वसङ्कुलम् प्रपेदे सुमहच्छ्रीमान् राजमार्गमनुत्तमम् अभ्यतीत्य ततो पश्यदन्तः पुरमनुत्तमम् ततस्तद्भरतः श्रीमानाविवेशानिवारितः समातामहमापृच्छ्य मातुलम् च युधाजितम् रथमारुह्य भरतः शत्रुघ्नसहितो ययौ रथान्मण्डलचक्रांश्च योजयित्वा परःशतम् उष्ट्रगोष्वखरैर्भृत्या भरतम् यान्तमन्वयुः बलेन गुप्तो भरतो महात्मा सहार्यकस्यात्मसमैरमात्यैः
आदाय शत्रुघ्नमपेतशत्रुर्गृहाद्ययो सिद्ध इवेन्द्रलोकात्। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 70तमः सर्गः।